नित्यानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यं एकं नित्यं विमलमचलं सर्वधी साक्षीभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। Nityanandam, we welcome all the devotees, disciples, viewers to this, who are viewing this Uttamottama Seva being offered at the feet of Sri Nityandeshwari Parashakti Sameta Sri Nityandeshwara Paramashiva at the Adi Kailasa Nityananda Peetham. Paramashiva, who is beyond the form and the formless, assumes form just for the sake of devotion of the devotees. Just as how Sri Krishna says in the Bhagavad Gita, Paritranaya sadhunam vinashaya cha dushkritam dharma samsthapanarthaya sambhavami yuge yuge. Bhagavan Sri Krishna says beautifully in the Bhagavad Gita that again and again He incarnates to establish the dharma and the science of enlightenment and to protect the righteous and destroy the evildoers. In this age, His Divine Holiness Bhagavan Sri Nityananda Paramashivam, being Paramashiva incarnate, has took up the responsibility and establishing Sri Kailasas and Sarvajna Peetas all over the world. Sri Kailasa is an enlightenment ecosystem which provides you with a space to move from man to divine, which helps you to become God. Paramashiva incarnates as Nijavatara for transmitting the experience of enlightenment. Sri Kailasa has a very temple-centric lifestyle. Temple-centric meaning like anything, the whole lifestyle will be based on the temple. Anything which will happen as a part of the lifestyle will be for Paramashiva. Temples are places where Paramashiva manifests as the Archavatara. Archavatara meaning Paramashiva manifests in the form of deity so we can worship him. We can do Alankaram, we can do Abhishekam, we can offer pujas to him. Through these pujas, when we connect to Paramashiva through these deities, we fall in the space of oneness. Swamiji once, while explaining the Ishavasya Upanishad, he had explained there are two paths to enlightenment, either Vipassana or Upasana. Vipassana is where you neglect everything and literally do tapas and experience the space of enlightenment. Another is the space of Upasana, which is through bhakti and through worshipping the deities with the form, we can experience enlightenment. Sri Krishna says in Bhagavad Gita, Kleshodhikatarastesham avyaktasaktachetasam avyaktahi gatir dukham dehabadbhir avapyate. Meaning, Krishna says that for the ones who are embodied, connecting with the formless is very difficult. As visualizing and connecting to the formless is difficult, one may not experience enlightenment through connecting to the formless. Paramashiva manifests out of his sheer grace and compassion as Archavatara for us to worship him, show our gratitude to him and connect to him.
Today, we'll be offering the Uttamottama Paksha Upachara Puja at the feet of Sri Nityandeshwari Parashakti Sameta Sri Nityandeshwara Paramashiva, who is manifesting as the Nijavatara, as His Divine Holiness, Supreme Pontiff of Hinduism, Bhagavan Jagadguru, Bhagavan Sri Nityananda Paramashivam, and also as the banyan tree, the Kalpavriksha, present here at the Adi Kailasa Nityananda Kshetra. Also, Paramashiva manifests as the Archavatara, as Swayambhu Nityandeshwara Linga. This Kshetra being so sacred that Paramashiva himself had manifested in physical form here thousands of years ago to reveal the signs of Vedagamas to Parvati, to Nandi, and to the Saptarishis. Also in the Treta Yuga, Bhagavan Sri Ramachandra Prabhu had received the Upanishads from Paramashiva in this very land. At the request of Sri Anjaneya Swami, Sri Ramachandra Prabhu had revealed the Muktikopanishad, which is the essence of all the 108 Upanishads, to Sri Anjaneya Swami. Sri Ramachandra Prabhu was a very great Shiva Bhakta, as many of us will know. He used to do Shiva Puja every day to the very same Swayambhu Nityandeshwara Linga, whom we worship till date. So let us now enter into the Uttamottama Paksha Upachara Puja. Sit with your head, neck and spine in a straight line, getting in the space of gratitude and deep restful awareness in your Anandaganda, getting into the space of receptivity for experiencing the space of Paramashivatva and experiencing the enlightenment through this puja. Let us now enter into the Uttamottama Paksha Upachara Puja.
श्री गुरुभ्यो नमः हरि ओम ज्ञानंदं परम सुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्याधिलक्ष्यं एकं नित्यं विमलमसलं सर्वधी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि नित्यानंदेश्वर परमशिव समारंभां नित्यानंदेश्वरी पराशक्ति मध्यमां अस्मदाचार्य पर्यन्तां वंदे गुरु परंपरां ललाटे त्रिपुंड्री निलकृत कस्तूरी तिलकः स्फुरणमालाधार स्फुरित गणिकोपी नवसनः दधानो दुस्तारं शिरसि फणिराजं दशिकलां प्रदीपस्सर्वेषां अरुणगिरि योगी विजयते। ओम गणानांद्वा गणपति कुंभवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनश्रृण्वन्नोतिभिस्सीदसादनम्। ओम श्री महागणपतये नमः। प्रणो देवी सरस्वती वादेभिर्वागिनीवती धीनाम् अवित्रवतो सरस्वत्यै नमः। श्रीगुरुभ्यो नमः हरि ओम। श्रीकान्तो मातुलो यस्य जननी सर्वमङ्गला जनकशङ्करो देवस्तं वन्दे कुञ्जराननम् यशिवो नाम रूपाभ्यां या देवी सर्वमंगला तयो संस्मरणात्मं सां सर्वतो जयमंगलम् सर्वतो जयमंगलम् सर्वतो जयमंगलम्। या देवी स्तोयते नित्यं विबुधैर्वेदपारगैः सामेव सदु जिह्वाग्रे ब्रह्मरूपा सरस्वती दोर्भिर्युक्ता चतुर्भिस्फटिकमणिमयी अक्षमालां दधाना हस्तेनैकेन पद्मं सितमपि च शुकं पुस्तकं चापरेण भासा कुन्धेन्दुशङ्खस्फटिकमणिभिभासमाना समाना सामेवाग्येवतेजं निवसतु वदने सर्वदा सुप्रसन्ना चतुर्मुखमुखाम्बोधबलहंसवधू मम मानसे रमतां नित्यं सर्वशुक्ला सरस्वती शारदा शारदाम्बोजवदनावदनाम्बुजे सर्वदा सर्वदा अस्माकं सन्निधिं सन्निधिं क्रियात्। श्रीकान्तद्रुहिणोपमन्युतपन स्कन्देन्द्रनिद्यादयः प्राचीना गुरवोऽपि यस्य करुणा त्रेषाद्गता गौरवम् तं सर्वादिगुरुं मनोज्ञवपुषं मन्दस्मितालङ्कृतं चिन्मुद्राङ्कितमुद्रपाणिनलिनं चित्ते शिवं कुर्महे। ॐ इन्धुनिभपञ्चमुखहस्तदशयुक्तं शूलमृगटङ्कमसि वज्रमभजं स्यात् पाशवरदाङ्कुशमणिज्वलनवामे श्वेतकमलासन सदाशिवस्वरूपम् श्यामनिभवेदकरवह्निनयनं स्यात् पङ्कजवराभजपाक्षसरयुक्तम् अङ्गहिमभूषणविचित्रवसनाड्यां तुङ्गमकुटोज्ज्वलमनोन्मणिस्वरूपम्। ॐ व्योमव्यापिने व्योमरूपाय सर्वव्यापिने शिवाय अनन्थाय अनाथाय अनाश्रिताय ध्रुवाय शाश्वताय योगपीठसंस्थिताय
नित्य योगिने ध्यानाहाराय ओम नमः शिवाय सर्वप्रभवे शिवाय ईशानमूर्धाय तत्पुरुषवक्त्राय अघोरहृदयाय वामदेवगुह्याय सद्योजातमूर्तये ओम नमो नमः गुह्यातिगुह्याय गोप्त्रे अनिधनाय सर्वयोगाधिकृताय सर्वविद्याधिपाय ज्योतिरूपाय परमेश्वरपराय अचेतनाचेतन व्योमिन्व्योमिन् व्यापिन्व्यापिन् अरूपिन्नरूपिन् प्रथमप्रथम तेजस्तेजः ज्योतिर्ज्योतिः अरूप अनग्नि अधूम अभस्म अनादि नानानाना धू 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 ओम भूः ओम भुवः ओम स्वः अनिधन निधन निधनोद्भव शिव सर्व परमात्मने महेश्वर महादेव सद्भावेश्वर महातेजः योगाधिपते मुञ्च मुञ्च प्रथम प्रथम सर्व सर्व भव भव भवोद्भव सर्वभूतसुखप्रद सर्वसान्निध्यकर ब्रह्म विष्णुरुद्रपर अनर्चितानर्चित असंस्तुता संस्तुता पूर्वस्थित पूर्वस्थित साक्षि साक्षि तुरु तुरु पतंग पतंग पिंग पिंग ज्ञान ज्ञान शब्द शब्द सूक्ष्म सूक्ष्म शिव सर्व सर्वदा ओम नमः शिवाय ओम नमो नमः शिवाय नमो नमः ओम ओम सद्योजातं प्रपद्यामि सद्योजाताय वै नमो नमः भवे भवे नाति भवे भव स्वमाम् अघोद्भवाय नमः अघोरेभ्योऽघोरेभ्यो अघोरचरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः श्रीनित्यानन्दे श्रीपराशक्तिसमेत श्रीनित्यानन्दे शरपरमशिवाय नमः धूपमाघ्रापयामि ओमुद्दीप्य स्वजातवेदो प्रज्ञम् पशुगच्छमख्यमावह जीवनं च दिशो दिश मानोऽधिगम्भीर्जातवेदो गामश्वं पुरुषं जगते अभिप्रदग्न आगहि श्रिया मा परिपातय ओं हम ओं शिवाय नमः नित्यानन्दे श्रीपराशक्तिसमेत नित्यानन्देश्वर परम शिवाय नमः दीपं दर्शयामि ओम अमृते अमृतोद्भवे अमृतवर्षिणि अमृतं श्रावय श्रावय स्वाहा श्री नित्यानन्देश्वरी पराशक्तिसमेत श्री नित्यानन्देश्वर परम शिवाय नमः नैवेद्यं निवेदयामि कर्पूरनीराजनम् ओम तन्महेशाय विद्महे वाक्शुद्धाय धीमहि तन्नः शिव प्रचोदयात् व्योम व्योमाय विद्महे सूक्ष्म सूक्ष्माय धीमहि तन्नः सूक्ष्म प्रचोदयात् सदाशिवाय विद्महे सहस्राक्षाय धीमहि तन्नः शिव प्रचोदयात् ओम हम हम शिवाय नमः श्रीनित्यानन्देश्वरी पराशक्तिसमेत श्रीनित्यानन्देश्वर परम शिवाय नमः कर्पूरनीराजनं सन्दर्शयामि रक्षान्धारयामि
ॐ सहनाभवतु सहनो भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्त्वमा विद्विषावहै ॐ शान्तिश्चान्तिश्चान्तिः ॐ ओषह्नवै वाजश्रवस सर्ववेदसन्ततौ तस्य हनचिकेतानाम पुत्र आस तगुंहकुमारगुं सन्तं दक्षिणासु नीयमानासु श्रद्धा विवेश सोमन्यत पीतोदकादग्धधृणा दुग्धदोहानिरिन्द्रियाः आनन्दानामते लोकास्तान् स गच्छति ताददत् सहोवाच पितरं तत कस्मै मां दास्यसीति द्वितीयं तृतीयं दगुंहोवाच मृत्यवे त्वादधामीति बहूनामेमि प्रथमो बहूनामेमि मध्यमः किगुस्विद्यमस्य कर्तव्यं यन्मयाद्य करिष्यति अनुपश्य यथा पूर्वे प्रतिपश्य तथा परे सस्यमिव मर्त्यः पश्यते सस्यमिवाजायते पुनः वैश्वानरप्रविशत्यतिर्ब्राह्मणो गृहान् तस्यैतागुं शान्तिं कुर्वन्ति हरवैव स्वतोदकम् आशा प्रतीक्षे सङ्गतकुं सूनृता चेष्टापूर्ते पुत्रपशुगश्च सर्वान् एतद्वृङ्गे पुरुषस्याल्पमेधसो यस्यानश्नन् वसतिर्ब्राह्मणो गृहे तिस्रो रात्रिर्यदवासीर्गृहे मे नश्नन् ब्रह्मन् नतिर्नमस्यः नमस्तेऽस्तु ब्रह्मन् स्वस्ति मेऽस्तु तस्मात् प्रतीत्रेन् वरान् वृणीष्व शान्तसङ्कल्पः सुमना यथा स्यात् वीदमन्युर्गौतमो माभिमृत्यो त्वत्प्रदृष्टं माभिपदे प्रतीतये तत्र जानां प्रथमं वरं वृणे यथा पुरस्ताद्भविता प्रतीत औद्धालकिरारुणिर्मत्प्रदृष्टः सुखग्रात्रिसहिता वीतमन्यस्त्वां ददृशिवान् मृत्युमुखात् प्रमुक्तम् स्वर्गे लोकेन भयं किञ्चनास्ति न तत्र त्वं न जरयापि भेति उभेति त्वाशनायापि पासे शोकातिगोमोदते स्वर्गलोके सत्त्वमग्निगुं स्वर्गमद्देशि मृत्यो प्रभ्रोहितगुं श्रद्धधानाय मह्यं स्वर्गलोका अमृतत्वं भजन्त एतद्वितीयेन वृणे वरेण प्रतेब्रवीमि ददु मे निबोध स्वर्ग्यमग्निं नचिकेतः प्रजानने अनन्तलोकाब्धिमतो प्रतिष्ठान् विद्धि त्वमेदं निहितं गुहायाम् लोकादिमग्निं तमुवाच तस्मै या इष्टकायावतीर्वा यथा वा स चापि तत्प्रत्यवधत्यतोक्थमतास्य मृत्युः पुनरेवाहतुष्टः तमब्रवीत् प्रीयमाणो महात्मा वरं तवेहाद्य दधामि भूयः तवैव नाम्ना भवितायमग्ने शृङ्गां चे मामनेकरूपां गृहान् त्रिणाचिकेतस्त्रिभिरेत्य सन्धिं त्रिकर्म कृतरति जन्म मृत्यो ब्रह्मयज्ञं देवमेढ्यं विदित्वा निचाये मागुं शान्तिमत्यन्तमेति त्रिणाचिकेतस्त्रयमेतद्विदित्वा यजेवं विद्वागश्चिनुते नाचिकेतं स मृत्युपाशान् पुरतः प्रणोद्य शोकातिगो मोदते स्वर्गलोके एष तेऽग्निर्नचिकेतस्वर्ग्योऽयमवृणीथ द्वितीयेन परेण एतमग्निं तवैव प्रवक्षन्ति जनासतृतीयं वरं नचिकेतो वृणीष्व येयं प्रेते विचिकित्सा मनुष्येऽस्तीत्येके अयमस्तीति चैके
एतद्विद्या मनुसिष्टस्त्वयाहं वरनामेश वरस्तृतीयः देवैरत्रापि विचिकित्सितं पुराण हि सुविज्ञेयमनुरेष धर्मः अन्यं वरं नचिकेतो वृणीष्व मामो परोतीरतिमासृजैनम् देवैरत्रापि विचिकित्सितं किल त्वं च मृत्यो यन्न सुविज्ञेयमाथ वक्ता चास्य त्वादृगण्यो न लभ्यो नान्यो वरस्तुल्य एतस्य कश्चित् शतायुषः पुत्र पौत्रान् वृणीष्व बहून् पशून् हस्ति हिरण्यमश्वान् भूमेर्महदायतनं वृणीष्व स्वयं च जीवचरदो यदिच्छसि एतत्तुल्यं यदि मन्यसे वरं वृणीष्व चिरजीविकां च महाभूमो नचिकेतस्त्वमेति कामानां त्वकामभाजं करोमि ये कामा दुर्लभा मर्त्यलोके सर्वा कामागच्छन्ददः प्रात्ययस्व इमा रामा सरदा सतूर्या न हि दृशा लम्बनीया मनुष्यैः आभिर्मत्प्रक्ताभिः परिचारयस्व नचिकेतो मरणं प्राक्षीः श्रोभावामर्त्यस्य यदन्तकैतत् सर्वेन्द्रियाणां जरयन्ति तेजः अपि सर्वं जीवितमल्पमेव तवैव वाः सवनृत्यगीते न वित्तेन दर्पणीयो मनुष्यो लप्स्यामहे वित्तमद्राक्ष्मचेत्वा जीविष्यामो यावदी शिष्यसि त्वं वरस्त्व मे वरणीयस्स एव अजीर्यतामृतानामुपेत्य जीर्यन्मर्त्यः क्वदस्तः प्रजानन् अभिध्यायन्वर्णरति प्रमोदानति दीर्घे जीविते कोरमेत यस्मिन्निदं विचिकित्सन्ति मृत्यो यत्सां पराजे महते ब्रूहिणस्तते योऽयं वरो गूढमनुप्रविष्टो नान्यं तस्मान् नचिकेता वृणीते अन्यस्त्रेजोऽन्यधुतैव प्रेयस्ते उभे नानार्थे पुरुषगुंसिनीतः तजो श्रेय आदधानस्य साधु भवति हीयते तार्त्य उप्रेयो वृणीते श्रेयश्च प्रेयश्च मनुष्यमेतस्तु सम्परित्य विविनक्ति धीरः श्रेयो हि धीरोऽभिप्रेयसो वृणीते प्रेयो मन्दो योगक्षेमाद्रिणीते सत्त्वं प्रियान् प्रियरूपागुश्च कामान् अभिध्यायन्नचिकेतो त्यस्राक्षीः नैतागुं शृङ्गामित्यमयीमवाप्तो यस्यां मज्जन्ति बहवो मनुष्याः दूरमेते विपरीते विशूसि अविद्याय विद्येति ज्ञाता विद्याभीप्सिनं नचिकेतसं मन्ये मत्वा काम भगवो लोलुपन्थ अभिध्यायन्मन्तरे वर्तमाना स्वयं धीरा पण्डितं मन्यमानाः दन्द्रम्यमाना परिजन्ति मूढा अन्धेनैव यमाना यथान्धाः न साम्बराजे प्रतिभाति बालं भ्रमाद्यन्तं वित्तमोहेन मूढम् अयं लोको नासि पर इति पुनः पुनर्वशमापद्यते मे श्रवणाद्यपि बहुभिर्यो न लभ्यो शृण्वन्तोऽपि बहवो जन्म विद्युः आश्चर्यो वक्ता कुशलोऽस्य लब्धा आश्चर्यो ज्ञाता कुशलानुशिष्टः न नरेणावरेण प्रोक्त एष सुविज्ञेयो बहुधा चिन्त्यमानः अनन्यप्रोक्ते गतिरास्त्रणीयास्त्यान्यबहु मनुप्रमाणात् नैषा तर्केण मतिरापणेया प्रोक्तान्येनैव सुज्ञानाय प्रेष्ट यान् त्वमापः सत्यधृतोर्बतासि त्वादृगन्नो भूयान् नचिकेतः पृष्टा जानाम्यह गुंसेवधीरित्यनित्यं न्यह्यद्रुवैर्प्राप्यते हि द्रुवन्दते ततो मया नाचिकेतश्चितो
नित्येर्द्रव्ये प्राप्तवानस्मि नित्यं कामस्यात्यं जगत प्रतिष्ठां गतोरानन्नभयस्य पारं स्तोमं महदुर्गाजं प्रतिष्ठां दृष्ट्वा धृत्या धीरो नचिकेतोऽस्त्राक्षीः तं दुर्दर्शं गूढमनुप्रविष्टं गुहाहितं गह्वरेष्टं पुराणम् अध्यात्मयोगादिगमेनमेवं मत्वा धीरो हर्षशोकौ जहाति एतच्छ्रुत्वा सम्परिगृह्यमर्त्या प्रवृह्य धर्म्या मनुमेतमाप्य समोदते मोदनीयगुं हि लब्ध्वा विवृतगुं सद्ध्वा नचिकेतसन्मन्ये अन्यत्र धर्मा धन्यत्रा धर्मा धन्यत्रास्मान् कृता कृतात् अन्यत्र भूताच्च भव्या च यत्पश्यसि तत्त्वदा सर्वे वेद यत्पदमामनन्ति तपागुंसि सर्वाणि च यद्वदन्ति यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं सङ्ग्रहेण ब्रवीम्यामित्येतत् एतद्येवाक्षरं ब्रह्म एतद्येवाक्षरं परम् एतद्येवाक्षरं ज्ञात्वा यो दधिच्छति तस्य तत् एतदालम्बनं श्रेष्ठमेतदालम्बनं परम् एतदालम्बनं ज्ञात्वा ब्रह्मलोके महीयते न जायते म्रियते वा विपश्चिन्नायं कुताश्चिन्न बभूव कश्चित् अजो नित्यशाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे हन्त चेन्मन्यन्ते हतं हदुग्नं हतश्चेन्मन्यते हतम् उभौ तौ न विजानीतो नायकं हन्ति न हन्यते अनोरणीयान्महतो महीयान् नात्मास्य जन्तोर्निहितो गुहायां समक्रतु पश्यति वीतशोको धातु प्रसादान्न हि मानमात्मनः हासीनो दूरं व्रजति शजानो जाति सर्वतः कस्तं मदं मदं देवं मदन्यो ज्ञातुमर्हति अशरीरगुं शरीरेष्वनवस्ते स्ववस्थितं महान्तं विभुमात्मानं मत्वा धीरो न शोचति नाजमात्मा प्रवचनेन लभ्यो न मे रजान बहुना श्रुतेन यमे वैष विवृणुते तेन लभ्यास्तस्यैषा आत्मा विवृणुते तनोगुं स्वाम् न विरतो दुश्चरितान्न शान्तो न समाहितः न शान्तमानसो वापि प्रज्ञानेनैनमाप्नुजात् यस्य ब्रह्म च क्षत्रं च उभे भवति ओदनः मृत्युर्यस्योपसेचनं कैतः वेद यत्र सः ॐ षण्णो मित्रश्चं वरुणः षण्णो भवत्वर्यमा षण्ण इन्द्रो बृहस्पतिः षण्णो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि हरिः ॐ तन्महेशाय विद्महे वाग्विशुद्धाय धीमहि तन्न शिव प्रचोदयात् व्योम व्योमाय विद्महे सूक्ष्म सूक्ष्माय धीमहि तन्न सूक्ष्म प्रचोदयात् सदाशिवाय विद्महे सहस्राक्षाय धीमहि तन्न शिव प्रचोदयात् श्रीनित्यानन्देश्वरी पराशक्तिसमेत नित्यानन्देश्वर परमशिवाय नमः सर्वोपचार पूजाते महामङ्गलकर्पूरनीराधनं सन्दर्शयामि रक्षां धारयामि
भद्रं कर्णे विश्रुनुजमदेवाः भद्रं पश्ये माशभिर्यजत्राः स्थिरैरङ्गीः सुष्टुपगुंसंस्तनोभिः व्यधेमदेवहि तञ्यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्षो अरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सभूमिं विश्वतो भृत्वा अत्यधिष्ठद्दशाङ्गुलम् पुरुष एवेदकं सर्वम् यद्भूतं यच्च भव्यम् उतामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा अथो जायागृश्य पुरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदे पुरुषः पादोऽस्येहाभवात्पुनः ततो विश्वं यक्रामते शासनानशने अभि तस्माद्विराजायत विराजोऽधिपुरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्मयिद्म शरद्धभिः सप्तास्यासन् परिधयः त्रिसप्तसमिध कृताः देवा यद्यज्ञम् तन्वानाः अवद्धन् पुरुषम् पशुम् तञ्यज्ञम् बर्हिषि प्रोक्षन् पुरुषम् जातमग्रतः तेन देवा अजदन्त साध्यार्षजस्तजे तस्माद्यज्ञात् सर्वहुतः संहृतम् मृषदाज्यम् पशुगस्ताग्रे वाजव्यान् आरण्यान् ग्राम्याश्चजे तस्माद्यज्ञात् सर्वहुतः ऋतस्तामानि जग्निरे छन्दागुंसिजग्निरे तस्मात् यजुस्तस्मादजायत तस्मादश्वाजायन्त एकेदो भजादतः गावोहजग्निरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं व्यधतुः कदिनाव्यकल्पयन् मुखङ्गिमस्य कौ बाहु का भूरोपादावुच्येते ब्राह्मणस्य मुखमासीत् बाहुराजन्यक्रदः ऊरोदस्य यद्वैष्यः पद्भ्यागुं श्रोत्राजायत चन्द्रभावनसो जातः चक्षुः सूर्य अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्य आसीदन्तरिक्षम् श्रीष्णोद्यो समवर्तत पद्भ्यां भूमिर्विदिशश्रोत्रात् तथा लोकागुङ्गकल्पयन् वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः धामानि कृत्वाभिवदन् यदास्ते धाता पुरस्साद्यमुदाचहार शक्रप्रविद्वान् प्रजिषश्चतस्रः तमेवं विद्वान्नमृत इह भवति नान्यः पन्था अजनाय विद्यते यज्ञेन यज्ञमयजन्तदेवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः अध्यसम्भूतपृथिव्यैरसा च विश्वकर्मणः समवर्तताधि
तस्य त्वष्टा विदधत् रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान्नमृत इह भवति नान्यपन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यः जपति देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुजाय ब्राह्मणे रुजं ब्राह्मं जनयन्तः देवा अग्रे तदभ्रुवन् यस्त्वेवं ब्राह्मणो विद्यात् तस्य देवा सन्वधे ह्रीश्च ते लक्ष्मेश पत्न्योः अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनो व्याप्तम् इष्टं मनिषान अमं मनिषान सर्वं मनिषान ॐ ब्रह्ममेधुमां मधुमेधुमां ब्रह्ममेव मधुमेधुमां यास्ते सोम प्रजावत्सोभिरसो अहम् दुःस्वप्नहन्दुरुस्सह यस्ते सोम प्राणाङ्गुस्ताञ्जुहोमि त्रिसुपर्णमजाजितं ब्राह्मणाय दद्यात् ब्रह्महत्यां वा एते घ्नन्ति ये ब्राह्मणा त्रिसुपर्णं पठन्ति ते सोमं प्राप्नुवन्ति आसहस्रात् पङ्क्तिं पुनन्ति ॐ राजाधिराजाय प्रसंयधाहिने नमो भयं वैश्रवणाय कुर्महे समे कामां कामकामाय मह्यं कामेश्वरो वैश्रवणा दधातु कुबेराय वैश्रवणाय महाराजाय नमः ॐ सदाशिवाय विद्महे सहस्राक्षाय धीमहि तन्नशिवप्रचोदयात् नित्यानन्दे श्रीपराशक्तिसमेत नित्यानन्दे सर्वपरमशिवाय नमः महामङ्गलकर्पूरनीरादनं सन्दर्शयामि रक्षान्धारयामि ब्रह्ममेधया मधुमेधया ब्रह्ममेव मधुमेधया अद्य नो देवस्सवितप्रजावत्सोभि सोऽभ्यगं परा दुःस्वप्नियगुं सुव विश्वानि देव सवितार्दुरितानि परा सुव यद्भद्रं तन्म आसुव मधुमातारितायते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्तोषतीः मधुनत्वमुतोषसि मधुमत्पातिभगुं व्रजः मधुद्योरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागुम् अस्तु सूर्यः माध्वीर्गावो भवन्तु नः च इमं त्रिसुपर्णमजाजितं ब्राह्मणाय दद्यात् भ्रूणहत्यां वा एते घ्नन्ति ये ब्राह्मणास्त्रिसुवर्णं पठन्ति ते सोमं प्राप्नुवन्ति आसहस्रात् पङ्क्तिं पुनन्ति ॐ ॐ
दशाङ्गं गुगुलोपेतं सुगन्धिं समनोहरम् आग्रेय सर्वदेवानां धूपायं प्रति गृह्यताम् नित्यानन्दे श्रीपराशक्तिसमेत नित्यानन्देश्वरपरमशिवाय नमः धूपमाघ्रावयामि साज्यन्त्रिपत्यसंयज्ञं वह्निना योजितं मया ग्रहाणमङ्गलं दीपं त्रैलोक्यतिमिरावहम् नित्यानन्दे श्रीपराशक्तिसमेत नित्यानन्देश्वरपरमशिवाय नमः दीपं दर्शयामि ॐ अमृते अमृतोद्भवे अमृतवर्षिणि अमृतं श्रावय श्रावय स्वाहा श्रीनित्यानन्देश्वरी पराशक्तिसमेत श्रीनित्यानन्देश्वरपरमशिवाय नमः नैवेद्यं निवेदयामि ॐ व्योमं व्योमाय विद्महे सूक्ष्मसूक्ष्माय धीमहि तन्न सूक्ष्मप्रचोदयात् तत्र सूर्यो भाति न चन्द्रधारकं प्रेमा विद्युत भान्तिगतोऽयमग्निः त्वमेव भान्तमनुभाति सर्वं तस्य भासात् सर्वमिदं विभाति श्रीनित्यानन्दे श्रीपराशक्तिसमेत श्रीनित्यानन्दे सर्वशिवाय नमः महामङ्गलकर्पूरनिरादनं सन्दर्शयामि रक्षां धारयामि पुष्पाञ्जलिः ॐ योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति यथेवं वेद योपामायतनं वेद आयतनवान् भवति ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरो नमः अन्तश्चरति भूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं वषट्कारस्त्वमिन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं प्रजापतिः त्वं तदाप आपो ज्योतिरसोमृतं ब्रह्म भूर्भुवः सुवरो यो वेदादो स्वरप्रोक्तो वेदान्तेत प्रतिष्ठितः तस्य प्रकृतिनश्च यः परः स महेश्वरः ॐ हं शिवाय नमः श्रीनित्यानन्देश्वरीपराशक्तिसमेत श्रीनित्यानन्देश्वरपरं शिवाय नमः वेदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि The first offering at the feet of Sri Nityanandeshwari Parashakti Samhita, Sri Nityanandeshwara Paramashiva, the offering of the Chatur Vedam. The Chatur Vedas, the four Vedas, are the source books, the authority books of Hinduism. In the Srimad Kalmikagama, Paramashiva reveals beautifully that the four Vedas were revealed from the four faces of Paramashiva, starting from the Sadyavajata, Aghora, Vamadeva and the Purusha. We will be offering this Chaturvedam, the Shastra, given by Paramashiva for us to adopt and live at the feet of Paramashiva himself. Devadevottamadevata sarvabhoma akhilandakoti brahmandanayaka Sri Nityanandeshwari Parashakti Sameta Sri Nityanandeshwara Paramashiva Rigveda Priya Rigvedam Avadharaya हरिः ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीलक्ष्मीं जातवेदो महावह तां महावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वम्बुरुधनं हरिः ॐ देवदेवोत्तमदेवता सर्वभौम अखिलाण्डकोटिब्रह्माण्डनायक
श्री नित्यानन्देश्वरी पराशक्ति समेत श्री नित्यानन्देश्वर परमशिव यजुर्वेद प्रिय यजुर्वेदम अवधारय। हरि ओम नमः शंभवे नमो ओम नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शङ्खाय च पशुपतये च नमः उग्राय च भीमाय च नमः अग्रेपदाय च धूरीपदाय च नमो हन्त्रे दहनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमः साराय नमः शम्भवे च मजो भवे च नमः शङ्कराय च मजस्कराय च नमः शिवाय च शिवधराय च। हरि ओम देवदेवोत्तम देवता सर्वभौम अखिलांड कोटि ब्रह्मांड नायक नित्यानन्देश्वरी पराशक्ति समेत श्री नित्यानन्देश्वर परमशिव सामवेद प्रिय सामवेदम अवधारय। अग्न आजाहि भीतजे गृहानो हव्यधातजे निहोता सत्य भरीषि ओम केनेषितं बदते प्रेषितं मनः केन प्राणः प्रथम प्रीतियुक्तः केनेषितां भाषमिमां वदन्ति चक्षुश्रोत्रं गभुदेवो जुनक्ति। हरिः ओम देवदेवोत्तम देवता सर्वभौम अखिलांड कोटि ब्रह्मांड नायक श्री नित्यानन्देश्वरी पराशक्ति समेत श्री नित्यानन्देश्वर परमशिव अथर्वणवेद प्रिय अथर्वणवेदम अवधारय। ओम षण देवीरशुष्टयमापो भवन्तु पीतये संयोरभिस्रवन्तु नः प्रजापतेन द्वदेतान्यन्यो विश्वा जातानि परिचापभूव यत्कामास्ते दुःखमस्तन्नो अस्तु भजग्स्यामपतजोरजीणाम्। हरिः ओम् द नेक्स्ट् आफरिङ्ग् At the Lord's feet of Sri Nityanandeshwar Parashakti Samhita, Sri Nityanandeshwar Paramashiva, and Sri Nityanandeshwar, our beloved Guru, Sri Nityanandeshwar, His Divine Holiness, Bhagavan Sri Nityanandeshwar Paramashiva, is the offering of the Agama Shlokas. The Agama Shlokas are the direct, living manual, practical manual, given by Lord Paramashiva himself to Devi Parvati and to the Sabdurishis. Under this very banyan tree, we will be offering the Agamas, the verses from the Agamas, which is compiled by His Divine Holiness Swamiji in the Jnana Paddhati, at the feet of Sri Nityanandeshwari Parashakti Samayata, Sri Nityanandeshwara Paramashiva. Deva Devottama Devata Sarvabhauma Akhilanda Koti Brahmanda Nayaka, Sri Nityanandeshwari Parashakti Samayata, Sri Nityanandeshwara Paramashiva, Agama Shloka Priya, Agama Shloka Navadharaya, Dahanapyajane Tena Prakashyam विदधाम्यहं सृष्टिस्थितिसंहृतिं च त्विदनुर्विदधाम्यहं तत्सिद्धिदं वरं देवं सर्वदुःखविमोक्षदं सर्वव्याधिहरं देवं सर्वामयहरं शिवम्। द नेक्स्ट् आफरिङ्ग् आन् द फीट् आफ् श्री नित्यानन्देश्वरी पराशक्ति समेत श्री नित्यानन्देश्वर परमशिव हिज़ आफरिङ्ग् आफ् द सामगान। देवदेवोत्तम देवता सर्वभौम अखिलांड कोटि ब्रह्मांड नायक श्री नित्यानन्देश्वरी पराशक्ति समेत श्री नित्यानन्देश्वर परमशिव सामगान प्रिय सामगानम अवधारय। ओम एतत् सामगायन्नास्ते हा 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 अहमन्नम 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 अहमन्नादो अहमन्नादो अहमन्नादः अहग्श्लोककृतः अहमस्मि प्रथमजारितास्य पूर्वं देवेभ्यो अमृतस्य नाभाजि यो मदधाति सै देवमावाह अहमन्नमन्नमदन्तमाद्मि अहं विश्वम्भुवनमभ्यभवम् सुवर्णज्योतिः
हरि ओम. The next offering at the feet of Sri Nityanandeshwara Parashakti Samhita, Sri Nityanandeshwara Paramashiva, is the offering of the stotras. The stotras are the compositions of the great rishis of the ancient times. In their devotion to Lord Paramashiva, they write these verses in the praise of Paramashiva. Deva Devottama Devata Sarvabhoma Akhilanda Koti Brahmanda Nayaka Sri Nityanandeshwari Parashakti Samhita Sri Nityanandeshwara Paramashiva Stotra Priya Stotram Avadharaya. जटाटवी गल जल प्रवाह पाविटस्थले करेवलम्ब्य लम्बितं भुजंगतुंगमालिकां डमड्ढमड्ढमड्ढमन्निनादमड्ढमर्वजं चकारचण्डताण्डवं तनोदुनः शिवशिवम् जटाकटाह सम्भ्रमं भ्रमन्निलिम्बनिर्झरी लवीति वल्लरी विराजमानमूर्धरी ढगढ्ढगढ्ढगद्वलल्ललाटपट्टपावके किशोरचन्द्रशेखरे रथि प्रतीक्षणं मम धराधरेन्द्र नंदिनी विलास बंधु बंधुर दिगंध संतति प्रमोद मान मानसे कृपा कटाक्ष धोरणी निरुद्ध दुर्धरा पति क्वचित दिगंबरे मनो विनोद मेडुमस्तुनी जटा भुजंग पिंगल स्फुरतमामनि प्रभा कदंब कुंकुम द्रवप्त लिप्त दिग्वधू मुखे मदांत सिंधुर स्फुरत गुत्तरीय मेदुरी मनो विनोदमद्भुतं बिभर्तु भूत भर्तरी सहस्रलोचन प्रभृत्य शेषलेख शेखर प्रसूल धूनि धोरणि निधूसराङ्गि पीठभू भुजंग राजमाललानि भंगजाट जूटक श्रियचिराय जायतं चकोर बंधु शेखरः ललाट जट्वरज्वल धनंजय स्फुलिंग निपीत पंच सायकं नमन्निलिम्बनायकं सुधामयूखलेखया विराजमान शेखरं महाकपाली संपदे शिरोजडालमस्तुन कराल बाल कट्टिगा दघद्धगद्गदज्वल धनंजयाहुति कृत प्रचंड पंच सायके धराधरेन्द्र नंदिनी कुचाद्रचित्रपत्रक प्रसल्पिनैक शिल्पिनी त्रिलोचने रथिर्मम नवीन मेघ मंडली निरुद्ध दुर्धर स्फुर कुहूनि शीतिनी तम प्रबद्ध बंध कंदर स्मरच्छितं पुरच्छितं भवच्छितं मखच्छितं गजच्चिकान्तकश्चितं तमन्तकच्छितं भजे अखर्व सर्व मंगला कदा कदंब मंजरी रस प्रवाह माधुरी विजृंभणा मधुव्रतम स्मरांतकम पुरांतकम भवांतकम मुखांतकम गजांतकांधकांतकम तमंतकांतकम भजे जयद्वदभ्र विभ्रम भ्रम भुजंगमश्वत विनिर्ग्रमक्रम स्फुरत कराल भाल हव्यवाट धिमिद्धिमिद्धिमिद्वनन् मृदंग तुंग मंगल ध्वनिक्रम प्रवर्तित प्रचंड तांडव शिव ओम नमो भगवते सदाशिवाय सकल तत्वात्मकाय सर्वमंत्र स्वरूपाय सर्वयंत्राधिष्ठिताय सर्वतंत्र स्वरूपाय सर्वतत्व विधुराय ब्रह्म रुद्रावतारिणे नीलकंठाय पार्वती मनोहराय सोम सूर्याग्निलोचनाय भस्मोद्धूलित विग्रहाय महामणिमकुटधारणाय माणिक्यभूषणाय सृष्टिस्थिते प्रलयकाल रौद्रावताराय दक्षाध्वरध्वंसकाय महाकालभेदनाय मूलाधारैकनिलजाय तत्त्वातीताय गंगाधराय सर्वदेवादिदेवाय षडाश्रजाय वेदांतसाराय त्रिवर्गसाधनाय अनंतकोटिब्रह्माण्डनायकाय वासुकितक्षककार्कोटकशङ्खगुल्लिकपद्ममहापद्मेति अष्टमहानागकुलभूषणाय प्रणवस्वरूपाय सिदाकाराय
आकाशधिक स्वरूपाय ग्रह नक्षत्र मालिने निष्कलाय कलंकरहिताय सकल लोकैक कर्त्रे सकल लोकैक भर्त्रे सकल लोकैक संहर्त्रे सकल लोकैक साक्षिणे सकल निगम गुह्याय सकल वेदांत पारगाय सकल लोकैक वरप्रदाय सकल लोकैक शंकराय शशांक शेखराय शाश्वत निजाभासाय निराभासाय निरामयाय निर्मलाय निर्लोभाय निर्मदाय निश्चिंताय निरहंकाराय निरंगुषाय निष्कारणाय निष्कलंकाय निस्संघाय निर्द्वंद्वाय निराधाराय निरागाय निष्क्रोधाय निर्मलाय निष्पापाय निर्विकल्पाय निर्भेदाय निष्क्रियाय निस्तुलाय निस्संशयाय निरंजनाय निरुपम विभवाय नित्यशुद्धबुद्धपरिपूर्णसच्चिदानन्दाद्वजाय परमशान्तस्वरूपाय।